नारायण गुरोः दर्शनमाला अध्यारोपदर्शनम् आसीदग्रे असदे वेदं भुवनं स्वप्नवत् पुनः ससर्ज सर्वं संकल्पमात्रेण परमेश्वरः वासनामयमेवादौ आसीदिदमथ प्रभुः असृजन् मायया स्वस्य मायावीवाखिलं जगत् प्रागुत्पत्तेरिदं स्वस्मिन् विलीनमथ वै स्वतः बीजादङ्गुरवत्स्वस्य शक्तिरेवासृजत् स्वयम् शक्तिस्तु द्विविधा ज्ञेया तैजसी तामसीति च सहवासो अनयोर्नास्ति तेजस्तिमिरयोरिव मनोमात्रमिदं चित्रं इवाग्रे सर्वमीदृशं प्रापयामास वैचित्र त्रिम भगवान् चित्रकारवत् आसीत् प्रकृतिरेवेदं यथादौ योगवैभवः व्यतनोदत योगीव सिद्धिजालं जगत्पतिः यदात्मविद्या संगोचस्तदा अविद्या भयंकरं नामरूपात्मनात्यर्थं विभातीह पिशाचवत् भयंकरमिदं शून्यं वेतालनगरं यथा तथैव विश्वमखिलं व्यकरोदद्भुतं विभुः अर्काद्यथाक्रमं विश्वं तथा नैवेदमात्मनः सुप्तेरिव प्रादुरासीत् युगपत् स्वस्य वीक्षया धानादिव वटो यस्मात् प्रादुरासीदिदं जगत् स ब्रह्मा स शिवो विष्णुः स पर सर्वैव सः स ब्रह्मा स शिवो विष्णुः स पर सर्वैव सः आ